मम बाहो अक्षरब्रह्मगुणात्तानन्दस्वामि महाराजम् आवाहयामि स्थापयामि पूर्वे ब्रह्म स्वरूपश्रीभगतजीमहाराजम् आवाहयामि स्थापयामि मनसा पूजयामि च स्थापनं च इष्टदेवता जी महाराजम आवाहयामि स्थापयामि देवी ब्रह्मस्वरूप श्री प्रमुख स्वामी महाराजम आवाहयामि स्थापयामि पितो प्रगट ब्रह्म स्वरूप श्री महंद स्वामी महाराजाय आवाहयामि स्थापयामि पुल्लि श्री लाला आनंदम च आवाहयामि स्थापयामि देव श्री गोपाळदासम च आवाहयामि स्थापयामि पितृ श्री कल्याणबाई जागा भक्तम

सदा मम ॐ श्री स्वामिनारायणाय नमः अक्षरपुरुषोत्तमाय नमः समर्पयामि अक्षरपुरुषोत्तमाय नमःष्पदक्षिणां समर्पयामि कलिवर्तिनिन्दु चन्दन सुमधो गन्धम् अक्षत मिलितं तथा अर्घ्यं समर्पते भक्त्या